श्रीगुरुभ्यो नमः। हरिः ओम्। अथ सुमध्वविजयः। द्वितीयः सर्गः। विज्ञानभानुमतिकालबलेन लीने दुर्भाष्यसन्तमससन्ततितो जनेन्धे मार्गास्ततां स्खलति खिन्नहृदो मुकुन्दं देवाश्च दुर्मुखमुखाः शरणं प्रजग्मुः। नातः कलौ त्रियुगुहूतिरनुद्बभूषुः ब्रह्माणमप्यनवतारमनादिदिक्षुः सर्वज्ञमन्यमनवेक्षसकार्यवीर्यं स्मेराननो भुवनजीवनमाबभाषे वेदान्तमार्गपरिमार्गणदीनदूनाः दैवीः प्रजाभिशरणाः करुणापदं नः आनन्दयेः सुमुखभूषितभूमिभागो रूपान्तरेण मम सद्गुणनिर्णयेन आदेशमौलिमणिमुज्ज्वलवर्णमेनं बद्धाञ्जलिर्मरुदनर्घमधत्तमूर्ध्ना हारावलीमिव हृदा विबुधेन्द्रयाञ्चां बिभ्रन्निजाननुजृगुक्षुरवातितीर्षत् कालः स एव समवर्तत नाम यावच्चिन्ताकुलं विविधसाधुकुलं बभूव वेदान्तसन्ततकृतान्तरसं न विद्मः श्रेयो लभेमहि कथं नु वयं बतेति तत्प्रीतये रजतपीठपुराधिवासी देवो विवेशपुरुषं शुभसूचनाय प्राप्ते महाय महिताय महाजनौघे कोलाहलेन सुकुतूहलनिप्रवृत्ते आविष्टवान् कुशलं पुरुषं प्रकृत्या प्रत्यायन्निजजनान् नितरामनृत्यत् उत्तुङ्गकेतुशिखरे सकृताङ्गहारो रङ्गान्तरे नटैवाखिलविस्मयात्मा आभाष्टश्रोत्रजनतां शपथानुविद्धम् उच्चैरिदं वचनमुद्धृतदोर्बभाषे उत्पत्स्यते जगति विश्वजनीनवृत्तिः विश्वज्ञेव भगवान् चिरादिहेति सद्वीपवारिनिधि सप्तकभूतधात्र्या मध्येऽपि कर्मभुवि भारतनामखण्डे काले कलौ सुविमलान्वयलब्धजन्मा सन्मध्यगेहकुलमौलिमणिर्द्विजोऽभूत् वेदाद्रिसद्रजतपीठपुरेश्वराभ्यां ग्रामो विभूषिततरशिवरूप्यनाम हेमादिराजविवराजदलावृतापः तस्याभवद्गुरुगुणः खलु मूलभूमिः रामाधिवेशितहरिस्वश्रुमौलिमाला राजद्विमानगिरिशोभितमध्युवास क्षेत्रं सपाजकपदं त्रिकुलैककेतुः कं यद्दधाति सततं खलु विश्वपाजात् अर्थं कमप्यनामं पुरुषार्थहेतुं पुंसां प्रदातुमुचितामुचितस्वरूपां कन्यां सुवर्णलसितामिव वेदविद्यां जग्राह विप्रवृषभप्रतिपादितां सः रेमेच्छयोपनिषदेव महाविवेको भक्तेव शुद्धकरणः परमश्रितालं मिथ्याभिमानरहितः पर एव मुक्त्या स्वानन्दसन्ततिकृता स्वतया द्विजेन्द्रः तस्य प्रभोश्चरणयोः कुलदेवतायाः भक्तिं बबन्धे निजधर्मरतः स धीरः विज्ञात भारतपुराणमहारहस्यं यं भट्ट इत्यभिवदन्ति जना विनीतं गोविन्दसुन्दरकथासुधया नृणाम् आनन्दयन्यखिल केवलमिन्द्रियाणि किन्तु प्रभो रजतपीठपुरे पदाब्जं श्रीवल्लभस्य भजतामपि दैवतानाम् इत्थं हरेर्गुणकथासुधया सुतृप्तो नैर्गुण्यवादिषु जनेष्वपि सग्रहेषु तत्त्वे सकालचलधीरति संशयालुः धीमान् धिया श्रवणशोधतया प्रदध्यौ त्राताय एव नरकास हि पुत्रनाम मुख्यावनं न सुलभं पुरुषादपूर्णात् तस्मात् समस्तविधपद्यमवद्यहीनं विद्याकराकृतिलभे महिकैरुपायैः पूर्वेऽपि कर्दमपराशरपाण्डुमुख्याः यत्सेवया गुणगणाढ्यमपत्यमापुः तं पूर्णसद्गुणतनं करुणामृताब्धिं नारायणं कुलपतिं शरणं व्रजेम इत्थं विचिन्त्य सविचिन्तमनन्यबन्धुः पृष्ठप्रदं रजतपीठपुराधिवासं भक्त्या भवाब्धिभवभङ्गदया शुभात्मा भेजे भुजङ्गशयनं दुषडब्धकालं
पत्न्या समं भगवतः स भजन् पदाब्जं भोगान् लघूनपि पुनर्लघयं चकार दान्तं स्वयं च हृदयं दमयं चकार स्वच्छं च देहमधिकं विमलीचकार तीव्रैः पयोवृतमुखैः विविधैर्वृताग्रैः जायापति गुणगणार्णवपुत्रकामौ सम्पूर्णपूरुषमतोषेतां नितान्तं देवेरिताविव पुरादितिकश्यपोतो नाथस्य भूरि करुणासुधयाभिषिक्तो श्रीश्रीधरप्रतितिशारशरीरयष्टि भूरिवृतप्रभुव दिव्यसुकान्तिमन्तौ तौ देयशुद्धिमतिमात्रमतालभेतां कान्तादृतौ समुचिते तव भारगर्भं सा भूसुरेन्द्रदुहिता जगदां हिताय अच्छाम्बरे वरजनी परिपूरिताशा भाविन्यपास्ततमसं विधुमाद्यपक्षात् तं पूर्वपक्षसितबिम्बमिव प्रवृद्धं यावद्विजेन्द्रवनिता शुशुवेत्र तावत् अंशेन वायुरवतीर्यसरूप्यपीठे विष्णुं प्रणम्य भवनं प्रेयो तदीयं सम्पूर्णलक्षणजनं नवराजमानद्वारान्तरं परमसुन्दरमन्दिरं तत् राजीवसत्पुरवरं भुवनाधिराजो निष्कासयन् परमसौ भगवान् विवेश सन्तुष्यतां सकलसन्निकरैरसद्भिः खिद्येत वायुरयमाविरभूत्पृथिव्याम् आख्यान् इति वसुरुदुन्दुभिमन्दनादः प्राश्राविकौतुकवशैरिहमानवैश्च नाथं निषेव्य भुवनानतिदूरमप्तः प्रज्ञो महप्रकृतिदुन्दुभिनादपूर्वात् पुत्रोद्भवश्रवणतो महदाप्यसौख्यं ज्ञानं परोक्षपदमप्यमतेष्टहेतुम् आविश्यवेश्मनिजनन्दनमिन्दुवक्त्रं भूयो विनन्द्य सुमुकुन्ददयां प्रवन्द्य जातस्य तस्य गुणजातवहस्य जात कर्मादिकर्मनिवहं विदधेषु कर्म ज्ञानार्थमेव यदभूतसुदेव येषः यद्वासुदेवपदभक्तिरतः सदासौ तद्वासुदेवपदमन्ववदन् सुरेन्द्राः तातेन यन्निगदितं सुतनामकर्त्रा पातुं पयांसि शिशवे किल गोप्रदोऽस्मै पूर्वालयस्वतसूनुतया प्रजातः निर्वाणहेतुमलभीष्टपरात्मविद्यां दानं ध्रुवं फलति पात्रगुणानुकूल्यात् अत्रस्तमेव सततं परिपुल्लचक्षुः कान्त्या विडम्बितनवेन्दुजगत्यनर्घ्यं तत्पुत्ररत्नमुपगृह्य कदाचिदप्तः सस्वामिने बुधमुपायनमर्पयत्सः नत्वा हरिं रजतपीठपुराधिवासं बालस्य सम्पदमनापदमर्थयित्वा साकं सुतेन परिवारजनान्वितोऽसौ प्रायान्निशीतसमये निजमेव धाम दोषेयुषां समवनेन वनेति भीमे तत्क्रीडितग्रह इहैकतमं तु दोद उद्वान्तरक्तमवलोक्य तमभ्यदायि केनाप्यहो न शुश्रुतुत्कतमेष इत्थम् आविश्य पूरशमवाच महाग्रहोऽसौ अस्मद्विहारसमयोपगतान् समस्तान् यच्छक्तिगुप्तरहितामलमस्मि हन्तुं लोकेश्वरस्य बदबालतमः किलेति स्तन्येन बालुमनुतोष्यमुः स्वधाम्नो माता कदाचन ययो विरहासहापि विश्वस्य विश्वपरिपालकपालनाय कन्यां निजामनुगुणां किल भीरुरेषा सा बालकं प्ररुदितं परिसान्त्वयन्ति मुग्धाक्षरेण वचसानुनिनाय मुग्धा माता ततात सुमुखेति पुनः प्ररोदीः माता तनोति रुचिरं त्वरितं तवेति रोधे क्रियासमपिहारत एव वृत्तेः पोतस्य मातिरिचिरादपि नागतायां जग्राह बालमतचैक्षतमात्रमार्गं सापि क्रियासमपिहारत एव बाला कर्तव्यमौढ्यमपि पद्य निरूप्य सातं प्राभोजयत् खलु कुलित्थकुलं प्रपक्वं शीतं पयोऽपि सततं परिपाययन्ती यस्योष्णरोगमतिवेलमशङ्कताम्बा नूनं पिपासुरतिरोदिति हन्त बालो दिङ्मां दयाविरहितां परकृत्य सक्ताम् इत्याकुलाग्रहमुपेत्य तदा प्रसन्नं पूर्णोदरं सुतवैक्षत विप्रपत्नी पृष्ट्वावगम्य सकलं च ततः प्रवृत्तं यूनाञ्च दुस्सहमिदं शिशुनोपभुक्तम् इत्थं विचिन्त्यतनयां बहुभर्त्सयन्त्या भीतं तयोतकुपितं मनुसानुतप्तम् आरोग्यशालिनि पुरेव तदापि पुत्रे
विस्मेरितामुपजगाम जनन्यमुष्य यस्य त्रिलोकजननी जननी विषेपी पीतेन विस्मयमवाप समस्तशक्तेः स्तन्यं मुहुः किल ददौ जननी गृहीत्वा क्षेमाय तं किल ददज्जनको जजाप अन्यो जनोऽपि किल लालयति स्म किन्तु सर्वोऽपि तन्मुखसुहासरसायनोत्कः देवादिसद्भिरनुपालितयादरेण देव्यात्मनेव विलसत्पदया निदान्तम् अव्यक्तया प्रथमतो वदनेस्य वाण्या शालीन एव भुवनाच्युतया विजह्रे प्राग्रिङ्खणं स्वयमतस्थितिमेष चक्रे पश्चाद्गतिं परिचयेन किल क्रमेण विश्वस्य चेष्टितमहो यदनुग्रहेण सर्वं तदस्य पवनस्य विडम्बनं हि पुच्छान्तमच्छमवलम्ब्य कदाचिदेशः प्रातर्व्रजात् व्रजत एव निजर्षभस्य प्रायात् प्रियस्य सहसा स्वजनैरदृष्टो नानावनेषु चरतश्चरतस्तृणानि उत्तुङ्गशृङ्गलसितस्य महिष्ठमूर्तेः पादावृतावनिलतस्य सुरन्द्रकस्य आश्रित्य तस्य शुशुभे अवयव एकदेशं बालो दिवाकर इवोदय पर्वतस्य लीलां करोति नुगृहान्तरगोऽनुबालः कूपान्तरेणुपतितप्रकृतिस्वतन्त्रः इत्थं विचिन्त्य समूहस्वजनो विमृग्य हन्तानवेक्षतनयं हृदि तापमाप बालस्य बालपरिलम्बनगोचरं त्वद्विश्वस्य तापि वचनं वनगोचरोक्तं यत्सायमैक्षतजनशिशुमाव्रजन्तम् एकाब्धकं वृषभबालकृतावलम्बं चिन्तामणीन्द्रमिव चिन्तचितं दरिद्रो विज्ञानमार्गं विष्णुपरं मुमुक्षुः नष्टं च नन्दनमिति स्वजनोऽस्य लब्ध्वा नातस्य तस्य तमनुग्रहमेव मेने लीलावसानसमये सहसा कदाचित् आर्यो मुनाभ्यवृत्तिं प्रतिचोद्यमानः रोद्धैश्च नोऽस्ति धनको वृषविक्रयीते प्रोवाच नन्दनमुखेन्दुमवेक्षमन्दं लीलाकरेण सकरेण सुकोमलेन बीजान्तराणि किल कानिचिदाशु तस्मै स्मित्वार्भकोऽभिमतनिष्कपदे यदादात् आदत्ततानि धनुको बहुमानपूर्वं लब्धं सुतादिति वदन् द्विजपुङ्गवेन कालान्तरे निजदने प्रतिदीप्सितेऽपि साक्षादमानवनवाकृतितः सलेभे विजच्छलेन पुरुषार्थमहो विशिष्टम् वासुदेवमिह वासुदेवता सत्कलामभिनन्दतं जनः वासुदेवमिति वासुदेवसन्नामकं विविधलीलमर्भकम् इति विहरति मह्यां विष्णुदासेऽपि गूढे समजनि सुजनानां चित्तमानन्दपूर्णम् उदयति घनमाला लीनभानौ च भानौ ननु जननयनाब्जैः लभ्यते लम्बिकासः इति श्रीमत्कविकुलतिलकत्रिविक्रमपण्डिताचार्यसुत श्रीनारायणपण्डिताचार्य विरचिते श्रीसुमध्वविजये महाकाव्यानन्दाङ्के द्वितीयः सर्गः सम्पूर्णं। श्रीकृष्णार्पणमस्तु।